ॐ गं गुरुभ्यो नमः। ॐ गं गणपतये नमः। ॐ सं सरस्वत्यै नमः। ओङ्कारपुरुळां जगज्जननी निन्पादं स्मरित्यन्वहं शङ्गाहीनमुरचिडां सविनयं सत्यं परं धीमहि कूजन्दं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविदाशाखां वन्दे वाल्मीकिकोकिलं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पदये नमः। संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहग्रहीताङ्गं माम् उद्धर भवान्नवात्। अष्टत्रिंशः सर्ग रामसमीपगमनम्। प्रतिगृह्य च तत्सर्वमुपाय नमुपाहृतं वानरान् सान्त्वयित्वा च सर्वानेव विसर्जयित्वा स हरिश्चूरांस्तान् कृतकर्मणा मेने कृत्यार्थमात्मानं राघवं च महाबलं स लक्ष्मणो भीमबलं सर्ववानरसत्तमम् अब्रवीत् प्रसृतं वाक्यम् सुग्रीवं सम्प्रहर्षयन् किष्किन्धाया विनिष्क्राम यदि ते सौम्य रोचते तस्य तद्वचनं श्रुत्वा लक्ष्मणस्य सुभाषितं सुग्रीवपरमप्रीतो वाक्यमेतदुवाचः एवं भवतु गच्छाव स्तेयं त्वच्छासने मया तमेव मुक्ता सुग्रीवो लक्ष्मणं शुभलक्षणं विसर्जयामास तदा तारा मात्मान्याश्च योषिताम् एदेतुच्चैर्हरिवरान् सुग्रीव समुदाहरे तस्य तद्वचनं श्रुत्वा हरया शीघ्रमाययो बद्धाञ्जलिपुडा सर्वे ये स्युः स्त्रीदर्शनक्षमा तानुवाच ततः प्राप्तान् राजार्कस्य दृशप्रभाम् उपस्थापयत क्षिप्रं शिबिकां मम वानरा श्रुत्वा तु वचनं तस्य हरय शीघ्रविक्रमां समुपस्थायामासु शिबिकां प्रियदर्शनं तामुपस्थापितां दृष्ट्वा शिबिकां वानराधिपा लक्ष्मणारुह्यतां शीघ्रमिति सौमित्रिमब्रवीत् इत्युक्त्वा काञ्चनं यानं सुग्रीव सूर्यसन्निभम् बृहद्भिर्हरिभिर्युक्ता मारुरोह स लक्ष्मण पाण्डरेणातपेत्रेण ध्रियमाणेन मूर्धनि शुक्लैश्च बालव्यजनैर्भूयमानैः समन्तता चङ्गभेरिनिनादैश्च वन्दिभिश्चाभिवन्दिताम् निर्ययौ प्राप्य सुग्रीवो राज्यश्रियमनुत्तमां स वानरशतैस्तीक्ष्णैर्बहुभिः शस्त्रपाणिभिः परिकीर्णो ययौ तत्र यत्र रामो व्यवस्थिता सतं देशमनुप्राप्य श्रेष्ठं रामनिषेवितम् अवतार महाते अवतारन् महातेज शिबिकाया स लक्ष्मण आसाद्य च ततो रामं कृताञ्जलिपुटो भवन् कृताञ्जलौ स्थिते तस्मिन् वानराश्चाभवंस्तथा तटाकमिव तद्दृष्ट्वा राम कुड्मलपङ्कजं वानराणां महत्सैन्यं सुग्रीवे प्रीतिमानभूत् पादयो पतितं मूर्ध्ना तमुत्थाप्य हरीश्वरं प्रेम्णा च बहुमानाच्च राघवः परिशस्वजे परिष्वज्य च धर्मात्मा निशीदेति ततो ब्रवीन् तं निषण्णं ततो दृष्ट्वा क्षितौ रामो ब्रवीत्वच धर्ममर्थं च कामं च काले यस्तु निषेवते विभज्य सततं वीरस राजा हरिसत्तमा हित्वा धर्मं तदार्थं च कामं यस्तु निषेवते
स वृक्षाग्रे यदा सुप्त पतितप्रतिबुध्यते अमित्राणां वधे युक्तो मित्राणां सङ्ग्रहे रदा त्रिवर्गफलभोक्तादु राजा धर्मेण युज्यते उद्योग समयस्त्वेष प्राप्तः शत्रुविनाशना स चिन्त्यतां हि पिङ्गेश हरिभिः सह मन्त्रिभिः एवमुक्तस्तु सुग्रीवो रामं वचनमब्रवीत् प्रनष्टात् श्रीश्च कीर्तिश्च कविराज्यं च शाश्वतं त्वत्प्रसादात्मः बाहो पुनः प्राप्तमिदं मया तदेव प्रसादाच्च भ्रातुश्च जयतां वरा कृतं न प्रतिकुर्याद्य पुरुषाणां सदूषकाम् एते वानरमुख्याश्च सदशः शत्रुसूदना प्राप्ताश्चादाय बलिना पृथिव्यां सर्ववानरान् वृक्षाश्च वहिदा शूरा गोलाङ्गूलाश्च राघवा कान्तारवनदुर्गाणामभिज्ञा घोरदर्शनां देवगन्धर्ववपुस्ताश्च वानरा कामरूपिण स्वे स्वे परिवृताः वर्तन्ते पतिराघवाम् शतैशतसहस्रैश्च कोटिभिश्च प्लवङ्गमा आयुधैश्चावृता वीरा शङ्कुभिश्च परं तपाम् अर्बुदैरर्बुदशतैर्मध्यैश्चान्दैश्च वानर समुद्रैश्च परार्धैश्च हरयो हरियूदपाम् आगमिष्यन्ति ते राजन् महेन्द्रसमविक्रमा मेरुमन्दरसङ्काशा विन्ध्यमेरुकृतालया ते त्वामभिगमिष्यन्ति राक्षसं ये सबान्धवं निहत्य रावणं सङ्ख्ये यानयिष्यन्ति मैथिलीं ततस्तमुद्योगमवेक्ष्य बुद्धिमान् हरिप्रवीरस्य निदेशवर्तिनः बभूव हर्षाद्वसुधादिपात्मजा प्रबुद्धनीलोत्पलतुल्यदर्शनाम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकाय संहितायां किष्किन्धाकाण्डे रामसमीपगमनं नाम 38 सर्गा।